भगवान श्री सीताराम जी, श्री बांके बिहारी और भगवती श्री दुर्गा देवी, वैष्णो माता, सभी आवाहित देवी देवताओं से हम प्रार्थना करेंगे कि जो भी हम आपका पूजन, अर्चन, वंदन, पाठ, अनुष्ठान करा रहे हैं, उसमें जो हमसे गलतियां हों हमें क्षमा करें, हमारी पूजा को स्वीकार करें। हमारे घर में, परिवार में सुख, शांति, समृद्धि प्रदान करें। ऐसी मंगल कामना करते हैं। आप हमारी प्रार्थना को स्वीकार करें। बड़े भाव से ध्यान करेंगे गणेश जी का। हरि ओम। आनो भद्राः क्रतव जन्तव्यसवातो दवधास अपरीतास उद्भिदाः देवानो जाथा सदामिद्ब्राधि असन्न प्रायुवो रक्षितार देवे देवे देवानां भद्रा सुमतिरिजो यातां देवानागुं रातिरभिनो निवर्ततां देवानागुं सख्यामुपासि धीमा वयं देवान आयोः प्रतिरन्तो जीवसे तान् पूर्वया निविदाहो महे वयं भगं मित्रमदितिं दक्षामस्त्रिधं मा अर्जमाणं वरुणगुं सोममश्विना सरस्वतीनः शोभगा मायस्करत तन्नो वातो मायो भुवातु भेखजन् तन्माता पृथिवी तत्पिताद्यौः तदग्रावाणः सोमसुतो मायो भुवस्तादसविनाशानुतं दृशनीयाज्योऽम्म तमीशानं जगतस्थो खस्पतिं धियञ्जिनवमवसि भूमहे वयं पूखानो जथा वेदसामसद्ब्राधि रक्षिता पायुरदब्धाः स्वस्तये स्वस्ति न इन्द्रो वृद्धशवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रिखादशवामरुतः प्रसीमातराः शुभञ्जाभानो विदथे कुजगमयाः अग्निजिह्वामनवः शूराचक्षासो विश्वेनो देवा अवशागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाच्छभिभजतराः वृद्धिरैरङ्गै तुष्टो वाग्गुंसस्तनो ब्रह्मसेमहि देवहितं जदायुः शतमेनु शरदो अन्ति देवा जतरानश्चकरा जरसं तनूनां मा पुतराशो जतरा पितरो भवन्ति मानो मध्यारेरिखता युर्गन्तौ आदित्यर्द्यौरदितिरन्तरिक्षमादितिर् माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना आदित्यर्जातमादित्यर्जानत्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्ट सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। बाएं हाथ में अक्षत ले लें, दाहिने हाथ से दो दो दाने बड़े भाव से गणेश जी के पास या थाली में छोड़ेंगे। ओम श्रीमन्महागणाधिपतये नमः। ओम लक्ष्मी नारायणाभ्याम नमः। ओम उमा महेश्वराभ्याम नमः। ओम वाणी हिरण्यगर्भाभ्याम नमः। ओम शची पुंदराभ्याम नमः। ओम मातृपितृ चरण कमलेभ्यो नमः। ओम इष्ट देवताभ्यो नमः। ओम कुल देवताभ्यो नमः। ओम ग्राम देवताभ्यो नमः। ओम वास्तु देवताभ्यो नमः। ओम स्थान देवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम सर्वेभ्यो तीर्थेभ्यो नमः। ओम श्री सीतारामाभ्याम नमः। ओम श्री बांके बिहारिण्यै नमः। ओम श्री गंगा देव्यै नमः। ओम श्री यमुना देव्यै नमः। ओम श्री सिद्ध बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः। ओम पुनः हाथ में अक्षत और पुष्प लेकर के बड़े भाव से भगवान गणेश का स्मरण करेंगे और भगवान गणेश से प्रार्थना करेंगे। उनके द्वादश नामों का ध्यान करते हुए बड़े भाव से उनका पूजन अर्चन वंदन करेंगे। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थ सिद्धयेत्। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं या पठे नरा न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं षड्भिर्मासे फलं भवेत् संवत्सरेण सिद्धिं च लभते नात्र संशया। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्यां भवेत् सर्वान् गणेशस्य प्रसादता। वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुर्भानु ब्रह्मा विष्णु महेश्वरा सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धयेत् सर्वकामार्थसिद्धयेत्। ॐ श्रीमन्महागणाधिपतये नमः। अथ संकल्पः। दक्षिण हस्ते अक्षत पुष्पाणि तांबूल द्रव्य दक्षिणानि गृहीत्वा 3 बार बोलिए ओम विष्णु ओम विष्णु ओम विष्णु। स्वस्ति श्री मनमुकुंद सच्चिदानंद रूपस्य पर ब्राह्मणो निर्वाच्य मायया यथाशक्ति प्रजम्भिता विद्या योगात् काल कर्म स्वभावाभिभूत महत्तो दिता अहंकार त्रयोभूतस्य विजयादि पंच केंद्रीय देवता निर्मितांड कटाहे चतुर्दश लोकात्मके लीलायांत मध्यवर्ते भगवता श्री नारायणस्य नाभि कमलोद्भूतस्य सकल लोकस्य पितामहस्य ब्रह्मण्यः सृष्टि कुर्वतस्दुर्धारणाय प्रजापति पार्थिव तस्य महापुरुषस्य श्री श्वेत वाराहवतारेण ध्रियमाणायामास्य धरित्रायां भूर्लोक संगीतायां सप्तद्वीप मंडितायां क्षीरोदादि समुद्र द्विज वलयीकृत लक्षयो जन विस्तृणे जम्बूद्वीपे स्वर्गादि शरद्भिः पाविते निखिल जन पावन कर्तभि शौनकादि महामुनि निवास भूते नैमिषारण्यादि मोक्ष साधन भूते श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य अद्य श्रीब्राह्मणो हि द्वितीयपरार्धे श्रीश्वेतवाराहकल्पे वैवस्वमन्वन्तरे अष्टाविष्टमे कलियुगे कलिप्रथमचरणे भूर्लोके भरतखण्डे भारतवर्षे आर्यावर्तांगते ब्रह्मवर्ते देशे अमुक पुण्य प्रदेशे बिहार प्रदेशे अमुक पुण्य दे मंडलांतर्गते मुजफ्फरपुर मंडलांतर्गते अमुक पुण्य जनपदांतर्गते मुजफ्फरपुर जनपदांतर्गते अमुक पुण्य पवित्र क्षेत्रे औराई क्षेत्रे अमुक पुण्य पवित्र ग्रामे राजखंड ग्रामे अमुक श्री भैरव स्थान निकटे श्री तेजनारायण शाही ग्रहे बौद्ध अवतारे अमुक नाम संवत्सरे कालयुक्त नाम संवत्सरे अमुक संवत संख्यायां 2082 संवत संख्यायां अमुकायने उत्तरायणे अमुक ऋतौ वसंत ऋतौ अमुक मासानां मासोत्तमे मासे माघ मासे अमुक पक्षे शुक्ल पक्षे तिथियायां पंचमी तिथियायां अमुक वासरे शुक्रवार वासरे अमुक राशि स्थिते श्री सूर्ये मकर राशि स्थिते श्री सूर्ये अमुक राशि स्थिते श्री चंद्रे मीन राशि स्थिते श्री चंद्रे श्री देव गुरौ शेषेषु गृहेषु यथा यथा राशि स्थान स्थेषु सत्सु एवं ग्रह गुण गण विशेषण विशिष्टायां शुभ पुण्य काले अमुक गोत्रोत्पन्नः शाण्डिल्य गोत्रोत्पन्नः अमुक नाम्नः श्री नीरज शाही नाम्नः यजमानस्य पत्नी नाम्नः सर्वमंगला शाही नाम्नः यजमानस्य माता नाम्नः निर्मला देवी नाम्नः यजमानस्य प्रथम भ्राता नाम्नः नीलेश शाही नाम्नः यजमानस्य द्वितीय भ्राता नाम्नः धीरज नाम्नः यजमानस्य पुत्री नाम्नः रिद्धि नाम्नः यजमानस्य पुत्रस्य नाम्नः रुद्रशाही नाम्नः यजमानस्य द्वितीयपुत्रस्य नाम्नः पार्थशाही नाम्नः सह परिवारोऽहं यज्ञे सह पत्नी कोऽहं। बोलिए श्रुति स्मृति पुराणोक्त शास्त्रोक्त वेदोक्त तंत्रोक्त पुण्य फल प्राप्त्यर्थम मम सकुटुम्बस्य सपरिवारस्य तथा च अन्येषां जनानां विशेषतया एतद् प्रान्तीयानां सर्वेषां स्त्री पुंसानां च नित्य कल्याण प्राप्त्यर्थम कायिक वाचिक मानसिक सांसर्गिक चतुर्विधि पाप क्षय पूर्वकम आध्यात्मिक आधिदैविक आधिभौतिक त्रिविध तापोप शांति सकल दुख शेष निवृत्ति पूर्वकम व्याधादि जरा मृत्यु रोग भय शोकाद्य सर्ग निवृत्ति दुरसरम मम जन्म कुंडल्याम प्रश्न कुंडल्याम लग्न कुंडल्याम गोचरे। च तन् महादशायाम् अंतर्दशायां प्रत्यंतर्दशायां प्रतिप्रत्यंतर्दशायां सूक्ष्म दशायां केचिद् विरुद्ध चतुष्टाष्टम द्वादश स्थान स्थित क्रूर ग्रहास्तै संसूचितं संसूचयिष्यमाणं पुत्र पौत्रादि संतते रवि छिन्नादि वृद्ध्यर्थम आदि इत्यादि नवग्रहानुकूलता सिद्ध्यर्थम इंद्रादि दश दिक्पाल प्रसन्नता सिद्ध्यर्थम धर्मार्थ काम मोक्ष चतुर्विधि पुरुषार्थ सिद्ध्यर्थम अप्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्मी चिरकाल संरार्थम सकल मन ईप्सित कामना सिद्ध्यर्थम लोके वा राजद्वारे सभायां न्यायालये उद्योगे कृषिकार्ये व्यापारे समाजे पि तद्वारे वा सर्वत्र यशो विजय कीर्ति लाभादि प्राप्त्यर्थम शत्रु पराजय सद्भीष्ट सकलोक्त कामना सिद्ध्यर्थम च इह जन्मनि जन्मांतरे वा सकल दुरितोपशमनार्थम ग्रहे विपुल धन धान्य ऐश्वर्यादि अभिवृद्धि पूर्वकम ग्रहे सर्वेषां जनानां शरीरे उत्पन्न एवं उत्पश्यमाण समस्त रोग व्याधि कष्ट पीड़ा निवारण पूर्वकम शरीरे दीर्घायुष्य नैरुच्य कीर्तिलाभ क्षेम स्थैर्य सद धर्म सद्बुद्धि सद्विद्या सद्विवेक सदाचारादि प्राप्त्यर्थम सनातन धर्मेस्मिन् अतिशय श्रद्धा भक्ति समृद्ध्यर्थम धार्मिक ग्रंथानां पुराणानां सर्वासां विद्यानां समृद्ध्यर्थम विशेषतया स्वधर्मे सनातन धर्मे प्रीति विवर्धन नार्थम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुर्भाग् भवेत्। सदुद्देश्य सिद्धि द्वारा विश्वेशन जगति सर्वविधि शांत्यर्थम धर्म ग्लान्य धर्म धर्माभ्युत्थान निवृत्ति पूर्वकम धर्म संस्थापनार्थम च पुण्यकाले अस्मिन् सकल दुरितोपशमनार्थम दुर्भिक्ष अतिवृष्टि अनावृष्टि विप्लव भूकंप पशु रोग कृषि कार्ये च उत्पन्न समस्त बाधा निवारणार्थम निर्विघ्नता पूर्वक प्रचुर अन्न उत्पादनार्थम राजभय चौर भय सर्प भय शत्रु भय अग्नि भय रोग भय यानपातनादि भय दुस्संग जन्य आकस्मिक भय तथा नानागत भय निवारणार्थम नवग्रह जन्य पीड़ा शांत्यर्थम उपस्थितानां सर्वेषां जनानां कल्याणार्थम च डाकनी शाकनी भूत प्रेत पिशाच बेतलादि भय निवारणार्थम विशेषतया जगन नियंता अनंत कोटि ब्रह्मांड नायकस्य भगवता सूर्यमंडलावर्ति जगद्वीज पुरुषोत्तम वैकुंठाधिपते श्री सीतारामयो वा साम्ब सदाशिवस्य वा लक्ष्मीनारायणयो वा जगदाम्बिकायो अनुग्रह प्राप्त्यर्थम सग्रह मखम शिवशक्ति तद्गत्वेन। श्री दीप देवता भैरव दीप देवता पूजनम पृथ्वी मातृका पूजनम श्री गौरी गणेश कलश देवता पूजनम श्री सप्तगत मातृका खोड़स मातृका पूजनम श्री 49 क्षेत्रपाल पूजनम श्री वास्तु पूजनम श्री सर्वतोभद्र मंडलस्थ प्रधान पूजनम श्री सूर्यादि नवग्रह पूजनम रुद्र कलश पूजनम इंद्रध्वज पूजनम श्री चतुर्लिंगतोभद्र मंडलस्थ पूजनम श्री प्रधान पीठ श्री गौरी तिलक मंडल पूजनम प्रधान कलश पूजनम ब्राह्मण वरण पूजनम ब्राह्मण द्वारा आवाहित प्रतिष्ठित देवी देवता पूजनम ब्राह्मण द्वारा अहं करिष्ये। ओम जाग्रतो दूरमुदैति दैवं ततुसुतज तथैवैति दूरंगमं ज्योतिघां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। संकल्प सिद्धिरस्तु। यजमान कल्याणास्तु। हाथ में अक्षत ले लीजिए बाएं हाथ में और दाहिने हाथ से कलश के अंदर छोड़िएगा। ओम पूर्वे ऋग्वेदाय नमः। ओम दक्षिणे यजुर्वेदाय नमः। ओम पश्चिमे सामवेदाय नमः। ओम उत्तरे अथर्ववेदाय नमः। ओम मध्ये अपां पते वरुणाय नमः। सर्वोपचारार्थे गंध अक्षत पुष्पाणि समर्पयामि। एक पुष्प में चंदन चावल लगा करके कलश के अंदर छोड़ दीजिए। ओम भूर्भुवः सर्वोपचारार्थे गंध अक्षत पुष्पाणि समर्पयामि। जलपात्रेऽस्मिन् अंकुश मुद्रायां साभरणी तीर्थ न्यायाहं धेनु मुद्रायां अमृतीकृत हुंग। ओम बम वरुणाय नमः, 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 बम वरुणाय नमः। हाथ में अक्षत फूल लेके के ध्यान करेंगे। ओम तत्वाजामि ब्राह्मणा वंदमानो तदा शास्ति यजमानो हविर्विः अहेडमानो वरुणेह बौद्धरुषगुं समान आयुः प्रमोखे। ओम भूर्भुवः स्वः श्री अपां पते वरुणाय नमः। अस्मिन् कलशे वरुणं साङ्गं सपरिवारं सायुधं सशक्तिक आवाहयामि स्थापयामि पूजयामि। कलशे वरुणाद्यावाहित देवतः सुप्रतिष्ठा वरदा भवन्तु। जल को घुमाएंगे। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जल स्नानं सन्निधं कुरु। सिंचन करिए। ओम पुनन्तु मां देव जनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः पुनीह मां। सूर्य भगवान के लिए अर्घ्य। ओम यहि सूर्य सहस्रांशो तेजोराशे जगदपते अनुकंपय मां भक्त्या ग्रहाणार्घं दिवाकरा। ओम भूर्भुवः स्वः श्री सूर्याय नमः। इमम् अर्घं समर्पयामि। ओम आकृष्णेन रजसा वर्तमान निवेशयन्नमृतं मृत्यं च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्न। ओम भूर्भुवः स्वः श्री सूर्याय नमः। ओम भूर्भुवः स्वः दीप पूजनम। भैरव दीप देवता का ध्यान करेंगे और अखंड दीप देवता का ध्यान करेंगे। ओम तीक्ष्ण दृष्ट महाकाय कल्पांत दहनोपनम भैरवाय नमस्तुभ्य मनुज्ञा दातुमर्हसि। ओम अग्नि ज्योतिखा ज्योतिष्मान्नु कवमो वर्चसः वर्चस्वान् सहस्रदाः असिसहस्रायत्वा। ओम भूर्भुवः स्वः दीपस्थ देवताय नमः। सर्वोपचारार्थे गंधक्षत पुष्पाणि समर्पयामि। ओम भूर्भुवः स्वः दीपस्थ देवताभ्यो नमः। सर्वोपचारार्थे गंधक्षत पुष्पाणि समर्पयामि। हाथ में अक्षत फूल लेकर के प्रार्थना कर लें दीप देवताओं से। ओम भो दीप देव रूपस्त्वं कर्म साक्षी हविघ्नकृता यावत् कर्म समाप्तिः स्यात् तावदत्र स्तरो भव। ओम भूर्भुवः स्वः। दीपदेवताभ्यो नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। घंटा का और शंख का पूजन कर दें। ॐ आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टानादं प्रकुर्वीत पश्यतां घण्टा प्रपूजयेत्। ॐ भूर्भुवः पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नो शङ्खः प्रचोदयात्। ॐ भूर्भुवः गरुणपूजनं घण्टापूजनं शङ्खपूजनं सर्वोपचारार्थे गन्धक्षतपुष्पाणि समर्पयामि। आएंगे और बड़े भाव से भगवती माता पृथ्वी का पूजन करेंगे। ओम जय जय सीताराम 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 जय सीताराम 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 सीताराम। ओम भूर्भुवः स्वः श्री पृथ्वी देव्यै नमः, आधार शक्ति नमः, धरा देव्यै नमः। हाथ में अच्छत फूल लेकर के ध्यान करें। ओम शोना पृथ्वी नो भवानिक्षरा निवेशनी यक्षानः शर्मा सा प्रथा। ओम भूर्भुवः स्वः पृथ्वी देव्यै नमः, आधार शक्ति नमः, धरा देव्यै नमः, भारत भूम्यै नमः। प्रार्थना पूर्वकम अनंत को ध्याये ध्यानम ध्यानार्थे अच्छत पुष्पाणि समर्पयामि। पुनः हाथ में जल से स्नान कराएंगे। पाद्योपाद्यम अर्घम मुखे सर्वांगे स्नानियम जलम समर्पयामि। जलम स्नानान्ते पंचामृत स्नानम। ओम पंचनद्यः सरस्वतीमपियन्ति स्रोतसः सरस्वती तो पंचधाशोद्देशे भव सरिता। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धजले स्नानं समर्पयामि। वस्त्रम् ओम युवा सुवासा परवीतयाग सहस्रेयान् भवति जायमान तं धीरा सकौण्यन्ति स्वाध्यो मनसा देवयन्तः। वस्त्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। चंदनम ओम त्वां गंधर्वा आगन त्वामिन्द्र त्वां बृहस्पति त्वामोगधे सोमो राजा विद्वान् यच्छमादमुच्यता। चंदनं धुलेपुरं समर्पयामि। चंदनान्ते अक्षतानि समर्पयामि। अक्षतान्ते पुष्पमाल्यां समर्पयामि। पुष्पमालान्ते धूपं दीपं समर्पयामि। धूपान्ते दीपान्ते हस्तो प्रक्षाल्यं हस्तो प्रक्षाल्यं ऋषिकेशाय नमो नमः। ओम भूर्भुवः स्वः पृथ्वी देव्यै नमः, आधार शक्ति नमः, धरा देव्यै नमो नमः। नैवेद्यम ओम नाभ्यायासीदन्तर्चगुंसी शणो देवः समवर्तत पद्भ्यां भूमृदिशा श्रोत्रा तथा लोकान् न कल्पयन्न। नैवेद्यं नैवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। ग्रासमुद्रिकां प्रदर्शयेत्। प्राणाय स्वाहा, उदानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, अपानाय स्वाहा। मध्ये मध्ये उत्तराभूषणम् आचमनीयं जलं समर्पयामि। धूपलं समर्पयामि। यलाङ्गलं शुद्धर्थे ताम्बूलं समर्पयामि। द्रवदक्षिणाम् ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकयासि सदाधार पृथिवी द्यामुते मां कस्मै देवाय हविकविधेयं मा कृताया पूजाय सद्गुण्यार्थे द्रवदक्षिणां समर्पयामि। द्रवदक्षिणान्ते प्रार्थनापूर्वकं बड़े भाव से भगवती माता पृथ्वी से प्रार्थना करेंगे कि जो भी हमने आपका पूजन अर्चन वंदन किया उससे आप हमें गलतियां हुई हों तो क्षमा करें, हमारा पूजन स्वीकार करें। बड़े भाव से हम प्रार्थना करेंगे। पृथिव्यां पुत्रास्ते जननी बहवः सन्ति सरलाः, परं तेषां मध्ये विरलतरलोऽहं तव सुतः। मदीयोऽयं त्यागः समुचितमिदं न तव शिवे, कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। ओम भूर्भुवः श्री पृथ्वी देव्यै नमः, आधार शक्ति नमः, धरा देव्यै नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। बड़े भाव से गणेश जी, माता गौरी और भगवान कलश और शब्दगीत मात का, खोड़स मात का, पंचांग पीठ का पूजन करेंगे। बड़े भाव से उनका पूजन, अर्चन, बंदन। हरि ओम मा ओम नमो गणेभ्यो गणपति भिक्षवो नमो नमो, भ्रातेभ्यो भ्रातपति भिक्षवो नमो नमो, ग्रतसेभ्यो ग्रतपति भिक्षवो नमो नमो, विश्वरूपेभ्यो विश्वरूपे भिक्षवो नमो नमो। ओम भूर्भुवः स्वः श्री गणपतये नमः। ओम आयं गोः प्रसन्नरक्रमीण सदनन्मातरं पुरः पितरं च प्रपयन्नत् स्वाहा। ओम भूर्भुवः स्वः श्री गौर्यायै नमः। ओम तत्वाजामि ब्राह्मणा वन्दमानस्तथा शास्ति यजमानो हविर्विः अहेडमानो वरुणेः बोद्धरुसगं समान आयुः प्रमोखिः। ओम भूर्भुवः स्वः श्री कलश देवताभ्यो नमः। गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना सुधा स्वाहा मातरो लोक मातरा धृति पुष्टि तथा तुष्टि आत्मना कुल देवता गणेशेनाधिका हेता वृद्धो पूजस्य षोडशा। ओम भूर्भुवः स्वः श्री खोड़समातकेभ्यो नमः, श्री सप्तगतमातकेभ्यो नमः, श्री लक्ष्मी धृति मेधा स्वाहा प्रज्ञा सरस्वती मांगलेषु प्रपूज्यन्ते सप्तेता घृतमातरा। ओम भूर्भुवः स्वः सप्तगतमातकेभ्यो नमः। ध्याये ध्यानं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। भगवान को आसन प्रदान करने के लिए हाथ में पुष्प ले लीजिए। ओम पुरुष एवेदगुं सर्वं यद्भूतं च भाव्यं मा उतामृतत्वशेषानो जदन्ये नातिरोहति। ओम भूर्भुवः स्वः श्री गणेशां काभ्यां नमः। आवाहित देवी देवताभ्यो नमः। आसनं समर्पयामि। 4 बार जल से स्नान कराइए। पाद्योपाद्यम अर्घम मुखे सर्वांगे स्नानियम जलम समर्पयामि। जलम स्नानान्ते पंचामृत स्नानम। ओम वृक्ष मे सुनताश्च मे पायश्च मे रसश्च मे घृतञ्च मे माधुश्च मे शक्तिश्च मे सपीतिश्च मे वृष्टिश्च मे जैत्रञ्च मे औदिविद्यञ्च मे जज्ञेन कल्पन्ताम्। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते गणेशां काभ्यां नमः। शुद्धजले स्नानम्। ओम शुद्धवालः सर्वशुद्धवालो मणिवाल अश्विनः श्वेताः श्वेताक्षोरुणतिरुद्राय पशुपतये कर्णाजाम अवलुत्रा रौद्रा नभोरूपाः पार्जन्याः। शुद्धजले स्नानं समर्पयामि। शुद्धजले स्नानान्ते वस्त्रम्। ओम युवा सुवासा परवीतयाग सौश्रेयान् भवति जायमानः तं धीरा सकवन्यन्ति स्वाध्यो मनसा देवयन्तः। वस्त्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। यज्ञोपवीतम्। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेः सहजं पुरस्तात् आयोषमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। ओम भूर्भुवः स्वः गणेशां काभ्यां नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। चन्दनम्। ओम त्वां गन्धर्वाः आकन त्वामिन्द्र त्वां बृहस्पति त्वामोगधे सोमो राजा विद्वान् यच्च महादमुच्यता। चन्दनं निलेपनं समर्पयामि। चन्दनान्ते अच्युतानि। ओम अच्छन्नमी मदन्तः या प्रिया अधुगता अस्तोगता। स्वभानवो विप्राणविष्टयमति जो जवेन्द्र ते हरि अक्षतानि समर्पयामि। अक्षतान् ते पुष्पमाल्या अमोघधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सरस्वरी वीरुधः पारिष्णवः पुष्पमाल्यां समर्पयामि। पुष्पमालान्ते दूर्वा ॐ माल्यादीनि सुगन्धीनि मालित्यादीनि वै प्रभु मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां मा। ॐ भूर्भुवः स्वः गणेशां काभ्यां नमः, गौर्याय नमः, कलशदेवताभ्यो नमः, पुष्पमाल्यां समर्पयामि। ॐ भूर्भुवः स्वः श्री पुष्पमाल्यां समर्पयामि। पुष्पमालान्ते दूर्वा चढ़ाइए। ओम कांडात कांडात परोहन्ति परुखा परुष्क परि एवा नो दूर्वे प्रतनु सहस्रेण शतेन च। ओम भूर्भुवः स्वः गणेशां काभ्यां नमः, कलशदेवताभ्यो नमः, दूर्वाङ्कुरां। ओम गणपतये नमः, ओम उमापुत्राय नमः, ओम अघनाशनाय नमः, ओम विनाकाय नमः, ओम ईशपुत्राय नमः, ओम सर्वसिद्धिप्रदाय नमः, ओम एकदंताय नमः, ओम राजवक्त्राय नमः, ओम मूषकवाहनाय नमः, ओम कुमार गुरुवे नमः, ओम चतुर्थीशाय नमः, गणपतये नमः। दूर्वां समर्पयामि। दूर्वान्ते बेलपत्र। नमो बेलमने च कवचने च नमो वरमणे च वरूधने च नमः, श्रुताय च सुसेनाय च नमो दुन्दुभ्याय च हनन्याय च। ॐ भूर्भुवः स्वः गणेशां काभ्यां नमः, गौर्याय नमः, कलशदेवताभ्यो नमः, सद्गतमातृकेभ्यो नमः। बेलपत्राणि समर्पयामि। बेलपत्रान्ते समीपत्र। ॐ अमङ्गलानां च शमनीं शमनीं दुष्कृतस्य च दुःस्वप्ननाशिनी धन्यां प्रपद्ये हम शमी शुभां। समीपत्राणि समर्पयामि। समीपत्रान्ते सिन्दूर। ॐ भूर्भुवः स्वः गणेशां काभ्यां नमः, गौर्याय नमः, सिंदूर चढ़ाएंगे। ओम सिन्धोर्व्यप्रादध्वने सुगणासो वात प्रमिया पयन्ति जिह्वाघृतस्य धारा अरुको न वाजी काष्ठा विदन्नोर्मिभिः पिन्नभानः। ओम भूर्भुवः स्वः श्री कुलसमातकेभ्यो नमः, सब्गितमातकेभ्यो नमः, गणेशां काभ्यां नमः, गौर्याय नमः, कलशदेवताभ्यो नमः, सिन्दूरं समर्पयामि। सिन्दूरान्ते अवीर गुलाल। ओम अहिरे वै भोगे पर्येति बाहुज्यायां हेतिं परिवाधमानः हस्तग्नो विश्वान् वयुयान् विद्वान् पुमा पुमा गोंशं परिवात विश्वतः। अवीरं च गुलालं समर्पयामि। सुगन्धित इत्र। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योन्मुक्षीयमामृतात्। सुगन्धित इत्रं समर्पयामि। धूप। ओम धूरस धूर्वधूर्वन्तं धूर्वतितं जोष्मान् धूर्वतितं धूर्वयं वयं धूर्वामह देवानामसि बभितमगुंससितमं पप्रितमं जुष्टतमं देवहूतमं मा। धूपं समर्पयामि। प्रज्वलद्दीपम्। ओम अग्नि ज्योति ज्योति अग्निः स्वाहा, सूर्यो ज्योति ज्योतिः सूर्यः स्वाहा, अग्निवर्चो ज्योतिवर्चः स्वाहा, सूर्यो वर्चो ज्योतिवर्चः स्वाहा, ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। ओम भूर्भुवः स्वः गणेशां काभ्यां नमः, प्रज्वलद्दीपं दर्शयामि। हस्तो प्रक्षाल्यं ऋषिकेशाय नमः। नैवेद्यम्। ॐ नाभ्यायासीदन्तर्चगुंसि शृणोद्योः समवर्ततापद्भ्यां भूमृदिशा श्रोत्रा तथा लोकान् कल्पयन्। नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयम्। नैवेद्यान्ते आचमनीयम। आचमन कराएंगे नैवेद्य के बाद, भोग लगाने के बाद भगवान को। ओम भूर्भुवः स्वः आचमनीयम जलम समर्पयामि। ग्रास मुद्रिकां प्रदर्शयेत्। ओम प्राणाय स्वाहा, उदानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, अपानाय स्वाहा। मध्ये मध्ये उत्तरापोषणम् आचमनीयम जलम समर्पयामि। करोतु वर्धनम्। ओम अग्गुंसुनाते अग्गुंसु प्रचितां परुगा परुगन्धस्ते सोमवधु मदाय रसो अच्युता। करोतु वर्धनान्ते चन्दनं समर्पयामि। कौन की है? ऋतुफलम् ओम जाः फल निर्जा अपलाः पुष्पाजाश्च पुष्पं बृहस्पति प्रसूतान् तानो मुञ्चन्त्व गुंहसा ऋतुफलं समर्पयामि। ऋतुफलान्ते आचमनीयं जलं समर्पयामि। ऐलां लौं शुद्ध्यर्थे ताम्बूलं समर्पयामि। आचमनीयं जलं समर्पयामि। द्रवदक्षिणां यद्दत्तं यत्परादानं यत्पूजार्च दक्षिणा तदग्निस्वेष्वकर्मणः स्वदेशेन दधता। ओं भूर्भुवः श्री भगवती गणेशां काव्यं नमः गौर्याय नमः सबकिं कलशदेवताभ्यो द्रवदक्षिणां समर्पयामि। कर्पूर नीराजनम्। ॐ कदलीगर्भसम्भूतं कर्पूरं तु प्रदीपितम् आरार्तिकमयं कुर्वे पश्य मे वरदो भव। ओं भूर्भुवः स्वः श्रीगणेशां काव्यां नमः गौर्याय नमः। कर्पूरनीराजनम् आरार्तिक्यं समर्पयामि। मन्त्रपुष्पाञ्जलिम्। ॐ चन्द्रेण चन्द्रमय जन्तदेव तानि धर्माणि प्रथमान्यासन्नातिहनाकं महिमानः सचन्त पूर्वे साध्याः शान्तिदेवाः। ॐ भूर्भुवः स्वः श्री पञ्चाङ्गपीठस्य देवताभ्यो नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि। प्रदक्षिणा। ॐ जे तीर्थानि प्रचरन्ति शिखाहर्तानि खङ्गिणः एकाग्ं सहस्रयोजनेव धन्वानि तन्मसि। ॐ भूर्भुवः स्वः श्रीगणेशां काव्यां नमः गौर्याय नमः कलशदेवताभ्यो नमः सब्जिमातकेभ्यो नमः खोडसमातकेभ्यो नमः। प्रदक्षिणायां समर्पयामि। प्रदक्षिणायान्ते विशेषर्घ। ॐ रक्ष रक्ष गणाध्यक्ष रक्ष त्रिलोक रक्षका भक्तानां भयं कर्ता त्राता भवभवर्णमात् द्वयमातुर्कृपा सिन्धो सारमातुगृजा प्रभ वरदस्तं वरं देहि वाक्षितं वाक्षितार्थदा अनेन सफलार्घेण सफलोऽस्तु वरदोऽस्तु फलदोऽस्तु सदा मम। भूर्भुवः स्वः श्रीगणेशां काभ्यां नमः। विशेषार्घं समर्पयामि। प्रार्थना पूर्वकम हाथ में अक्षत फूल लेकर के प्रार्थना करेंगे भगवान से। ॐ विघ्नेश्वराय वरदाय सुराप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतिय विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। त्वां वैष्णवी शक्तिनरन्तवी विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेत त्वं वै प्रसन्ना भुवमुक्तहेतु त्वं वै प्रसन्ना भुवमुक्तहेतु। नमो नमस्ते स्वर्गप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपाशहस्ताय जटासनाय जलाधिनाथाय नमो नमस्ते। ॐ भूर्भुवः स्वः श्रीगणेशां काव्यं नमः गौर्याय नमः कलशदेवताभ्यो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ भूर्भुवः स्वः श्री सद्गीतमातकेभ्यो नमः कोडसमातकेभ्यो नमः। प्रार्थनापूर्वकम् अनंत कोटि नमस्कारान् समर्पयामि। वसुधारा देव्यै नमः। राम शुभा ओम वसुधारा यै नमः। श्री सप्तकितमातृका खोडसमातृका प्रियंतान नमः। संशक्राय नमः इंद्राय नमः इंद्रचौराय नमो नमः। पाला कुंडली दंड पाणि तरुण तिमिर नीला ब्याल यज्ञोपवीति क्रतु समय सपर्या। विघ्न विच्छेद हेतु जयति बटुकनाथा सिद्धिका साधकानाम्। ओम भूर्भुवः स्वः 49 क्षेत्रपाल देवताभ्यो नमः। ध्याये ध्यानं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। पुनः हाथ में भगवान का ध्यान करेंगे, उनका पूजन अर्चन वंदन करेंगे। ओम वास्तोस्पते प्रतिजानीयस्मान् स्ववेशो अनमीयो भवानः यत्त्वेमहि प्रतितन्नो जुघसन्नो भव द्विपदे सं चतुष्पदे। ओम भूर्भुवः स्वः श्री शिक्षादि मंडलस्थ वास्तु देवताभ्यो नमः। ध्याये ध्यानं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। और श्री बांके बिहारी भगवान का ध्यान करेंगे, श्री सीताराम जी महाराज का ध्यान करेंगे। लोकाभिरामं रणरंगधीरं राजीव नेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। ओम भूर्भुवः स्वः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः कृष्णनाशाय गोविंदाय नमो नमः। ओम भूर्भुवः स्वः श्री सीतारामाभ्यां नमः। श्री सर्वतोभद्रमंडल देवताभ्यो नमः। ध्याये ध्यानं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। पुनः हाथ में अक्षत फूल लेकर के भगवान को आसन प्रदान करें। ओम सहस्राशी रेखा पुरुषः सहस्राक्षः सहस्रपात सभोमिगुं सर्वत्र प्रतिष्ठा। ओम भूर्भुवः स्वः श्री सर्वतोभद्रमंडल देवताभ्यो नमः। श्री 49 क्षेत्रपाल देवताभ्यो नमः। श्री वास्तु देवताभ्यो नमः। दिव्य आसनम समर्पयामि। जल से स्नान कराएंगे 4 बार। ओम आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। ओम भूर्भुवः स्वः जलम स्नान्यं समर्पयामि। जलम स्नानान्ते पंचामृत स्नानम। ओम उच्च मे सुनताश्च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे शक्तिश्च मे सपीतिश्च मे वृष्टिश्च मे जैत्रञ्च म औदिविद्यञ्च मे जगेन कल्पन्ताम्। ओम भूर्भुवः स्वः पंचाम स्नानं समर्पयामि। पंचाम स्नानान्ते शुद्धजले स्नानं समर्पयामि। ओम नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। शुद्धजलस्नानं समर्पयामि। शुद्धजलस्नानान्ते वस्त्रम्। ओम सुजातो ज्योतिखा सहस्रमा वारुतमाथत स्वावासो अग्ने विश्वरूपगुं संव्यवस विभावसो। ओम भूर्भुवः स्वः वस्त्रं समर्पयामि। वस्त्रान्ते यज्ञोपवीतम्। ओम नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो यस्य सात्वनो हन्तेभ्यो करन्नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते चन्दनम्। ओम श्रीखंडनं चंदनं दिव्यं गंधार्जं सुमनोहरं विलेपनं सुरश्रेष्ठं चंदनं प्रतिगृह्यताम्। अक्षत चंदनं समर्पयामि। चंदनान्ते अक्षतानि समर्पयामि। अक्षतांश निर्मलान् शुद्धान् मुक्ताफलसमन्वितान् ग्रहाणेतान् महादेवी मे निर्मलोधियम्। श्री वास्तुमंडल देवताभ्यो नमः। क्षेत्रपाल देवताभ्यो नमः। सर्वतोभद्रमंडल देवताभ्यो नमः। अक्षतानि समर्पयामि। फूलमाला। ओम पत्रं पुष्पं फलं तोयं रत्नानि विविधानि च ग्रहाणार्घं मया दत्तं देहि मे वाञ्छितं फलम्। मंदार पारिजाताभि पाटलिकेत कानि च जाति चंपक पुष्पाणि गृह्णामानि शोभनम्। ओम भूर्भुवः स्वः पुष्पमाल्यां समर्पयामि। पुष्पमालान्ते दूर्वा। ओम काण्डात् काण्डात् परोहन्ति परुघावरुषकपरि एवानो दूर्वे प्रतनु सहस्रेण सतिन च दूर्वाङ्कुरां समर्पयामि। दूर्वान्ते बेलपत्र। नमो बिल्मने च कवचने च नमो बर्मणे च बरूधने च नमः श्रुताय दर्शुतसेनाय च नमो दुन्दुभ्याय च। बेलपत्राणि समर्पयामि। बेलपत्रान्ते समीपत्र। ओम अमंगलानां च शमनी शमनी दुष्कृतस्य च दुःस्वप्ननाशिनी धन्यां प्रपद्येयं समीशुभां। समीपत्राणि समर्पयामि। समीपत्रान्ते समीपत्राणि समर्पयामि। समीपत्रान्ते सिंदूर। ओम सिंधोरिवस्म प्राग्वनेशो घनाशो वात प्रमियाज वागतसधारा अर्घो नवाजी काष्ठाविदन्नोर्मिभिः पिन्नवानः। सिंदूरं समर्पयामि। सिंदूरान्ते अबीर गुलाल। ओम अहिरे वै भोगै परेति बाहुज्यां हेतिं परिबाधमानस्तग्नो विश्वान् वह्यान् विद्वान् पुमा पुमाग्ं सम्परिपात विश्वतः। अबीरं च गुलालं समर्पयामि। सुगन्धित इत्र। ओम तैलानि च सुगन्धानि द्रव्याणि विविधानि च मया दत्तानि लेपार्थं गृहाण परमेश्वर। सुगन्धित इत्र सुगन्धित द्रव्याणि समर्पयामि। धूप। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। सुगंधित इत्रं समर्पयामि। सुगंधित्रान्ते धूप। ओम धूरस धूर्वधूर्वन्तं धूर्वतं जोष्मान् धूर्वतितं धूर्वयं वयं धूर्वामः देवानामसि पवितमगुंससितमं पवृतमं जुष्टतमं देवहूतमं मा धूपं समर्पयामि। धूपान्ते प्रज्वलद्दीपम्। ॐ चंद्रमा मनसो जातचोः सूर्यो अजायत रुद्राद्वायुश्च प्राणश्च मुखदग्निरजायत। धूपं दर्शयामि। प्रज्वलद्दीपं दर्शयामि। हस्तो प्रक्षाल्यं ऋषिकेशाय नमो नमः। नैवेद्यम्। नैवेद्यं नैवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। हाँ लगे ना, क्या वो है 2 3 4 5 एक और लगे 7 होगा नहीं। आचमनीयं जलं समर्पयामि। ग्रासमुद्रिकां प्रदर्शयेत्। प्राणाय स्वाहा, उदानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, अपानाय स्वाहा। मध्ये मध्ये उत्तरापूषणम् आचमनीयं जलं समर्पयामि। करोद्वर्धन। ॐ अग्गुंसुनाते अग्गुंसो प्रचितां परुका परो गन्धर्ते सोममधुमधाय रसो अच्युता। ॐ भूर्भुवः स्वः श्री 49 क्षेत्रपाल देवताभ्यो नमः। वास्तु देवताभ्यो नमः। श्री सर्वतो भद्रमंडल देवताभ्यो नमः। करोत वर्धनान्ते ऋतुफलम्। ॐ ऋतुफलानम्। ॐ जाः फलनिर्या अफला पुष्पा जाश्च पुष्पाणि बृहस्पति प्रसूतान् तानो मुञ्चन्तु गुंहसः। ऋतुफलं समर्पयामि। ऋतुफलान्ते आचमनीयं जलं समर्पयामि। ऐलाङ्गलोमुखशुद्धर्थे ताम्बूलं समर्पयामि। ॐ जत्पुरुषेण हविगते वजज्ञमतन्वतावसन्तोषासीद जाङ्ग्रीमहाशरद्धविः। ऐलाङ्गलोमुखशुद्धर्थे ताम्बूलं समर्पयामि। ताम्बूलान्ते द्रव्यदक्षिणाम्। ॐ हिरण्यगर्भः समवतताग्रे भूतस्य जातः पतिरेकयासि सदाधार पृथिवीध्यामुते मां कस्मै देवाय हविकविधेयं मा कृतायः पूजाया सद्गुण्यार्थे समर्पयामि। कर आरार्तिक्यम्। ॐ कर्पूरनीराजनम्। ओम आरार्ति पार्थगुं रजः पितरो प्राहि धामभि दिवः सदगुं शिवहतिवि तिष्ठ आत्वेषां वतते तमः। ओम भूर्भुवः श्री 49 क्षेत्रपाल देवताभ्यो नमः। सप्तो भद्रमंडल देवताभ्यो नमः। वास्तु देवताभ्यो नमः। कर्पूर नीराजनम् आरार्तिक्यं समर्पयामि मंत्र पुष्पांजलिम्। ओम चंदेन चंदमय जंत देवास्तानि धर्माणि प्रथमान्यासन्ना तेहनाकं महिमानः सचन्त तत्र पूर्वे साध्याः शान्ति देवाः। ओम भूर्भुवः श्री 49 क्षेत्रपाल देवताभ्यो नमः। मंत्र पुष्पांजलिं समर्पयामि प्रदक्षिणायाम्। ओम ओम भूर्भुवः ओम जय तीर्थानि प्रचरन्ति सखाहर्तानि खङ्गिणा ते काग्गुं सहस्रयोजनेव धन्वान् तन्मसि। प्रदक्षिणायां समर्पयामि। प्रदक्षिणायान्ते हाथ में अक्षत फूल लेकर के प्रार्थना करेंगे 49 क्षेत्रपाल भगवान से। ओम भूत प्रेत पिशाश्चैव आवृतं शूलपाणिनम् आह्वाये क्षेत्रपालं तु कर्मण्यस्मिन् सुखायनः। ओम भूर्भुवः क्षेत्रपाल देवताभ्यो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। वास्तुमंडल देवताभ्यो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। ओम शिक्षाधिकामे खलु वास्तुदेवा गृह्णन्तु पुष्पाञ्जलिमेव शीघ्रं पीडाहारा भव्य करा विशालः नमामि भूपालन तत्पराश्च। ओम भूर्भुवः क्षेत्रपाल ओम भूर्भुवः वास्तुदेवताभ्यो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। श्री सर्वतोभद्रमंडल देवताभ्यो नमः। प्रार्थनापूर्वकं अनंतकोटि नमस्कारान् समर्पयामि। यं ब्रह्मा वरुणेन्द्र रुद्रमर्ता स्तवन्त्रिदेभ्यस्तवे वेदै साङ्गपदक्रमोपनिषदै गायन्ति यं सामगा ध्यानावस्थितगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। ओम भूर्भुवः श्री सर्वतोभद्रमंडल देवताभ्यो नमः। प्रार्थनापूर्वकं अनंतकोटि नमस्कारान् समर्पयामि। हाथ में जल ले लें। अनेन पूजनेन कृतेन श्री सर्वतोभद्रमंडलस्थ क्षेत्रपाल देवता वास्तुदेवता पूजनेन प्रियन्तान् नमः। पुनः हाथ में अक्षत फूल लेकर के श्री सूर्यादि नवग्रह देवताओं का ध्यान करेंगे। ओम ब्रह्मा मुरारी त्रिपुरांतिकारी भानु शशि भूमसुतो बुधश्च गुरु शुक्राशनिराहुकेतवा सर्वे ग्रहा शांतिकरा भवन्तु। ओम भूर्भुवः श्री सूर्यादि नवग्रह देवताभ्यो नमः। ध्याये ध्यानं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। रुद्र कलश देवताओं का ध्यान करें। नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम भूर्भुवः श्री चतुर्लिंगतो भद्र देवताभ्यो नमः। ओम असंख्याता सहस्राणि जय रुद्रा अभिभूम्यां ते काग्गुं सहस्रयोजने वधन्वान् तन्मसि। ओम भूर्भुवः रुद्रकलश देवताभ्यो नमः। ध्याये ध्यानं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। 4 बार जल से स्नान कराएंगे। ओम पाद्योपाद्यम अर्घम मुखे सर्वांगे स्नानियम जलम समर्पयामि। पंचाम स्नानम। ओम पंचनद्या सरस्वतीमपियन्त स्रोतसा सरस्वती तु पंचदाशोदेशे भवसरिता पंचाम स्नानं समर्पयामि। पंचाम स्नानान्ते शुद्धजले स्नानम। ओम शुद्धबाल सर्वशुद्धबालो मणिबालस्विना श्वेता श्वेताक्षरुणस्तरुद्राय पशुपते कर्णाजाम अवलिता रौद्रा न भूरूपाः पार्जन्या शुद्धजले स्नानं समर्पयामि। शुद्धजले स्नानान्ते वस्त्रम। ओम युवा सुवाचा परिवीत्यागा सहस्रेयान् भवति जायमाना तं धीरज गमन्यन्ति स्वाद्यो मनसा देवयन्तः वस्त्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। यज्ञोपवीतम्। ओम यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। चंदनम। ओम त्वां गंधर्वा अकन त्वामिन्द्र त्वां बृहस्पति त्वामोकधे सोमो राजा विद्वाने च मादमुच्यता। ओम भूर्भुवः चंदनं लेपनं समर्पयामि। चंदनान्ते अक्षत। ओम छन्नमी मदन्तः प्रिय अदुगतस्तोकत स्वभानविष्टमति जोजवेन्द्रते हरिचनानि समर्पयामि। स्तान्ते पुष्पमाला। ओमौषधीः प्रतिमो तद्वं पुष्पवतीः प्रसूवरीः अश्वायु सरस्वरी विरुदा पारिष्णवः पुष्पमाल्यां समर्पयामि। पुष्पमालान्ते दूर्वा। पुष्पमाल्यां समर्पयामि। पुष्पमालान्ते दूर्वा। ओम कांडात् कांडात् परोहन्ति परुखा परुष्कपरि एवा नो दूर्वे प्रतनुसहस्रेण शतेन च दूर्वाङ्कुरां समर्पयामि। दूर्वान्ते बिलपत्राणि। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिदायुधं त्रिजन्म पापसंहारं बिल्लपत्रं शिवार्पणं सशाकै बिल्लपत्रश्च अयच्छिद्रे कोमले शुभे शिवपूजां करिष्यामि बिल्लपत्रं शिवार्पणम्। ॐ भूर्भुवः बिल्पत्राणि समर्पयामि। बिल्पत्रान्ते समिपत्राणि। ओम अमङ्गलानां शमनीं शमनीं दुष्कृतस्य च दुःस्वप्ननाशिनी धन्यां प्रपद्येयं समीं शुभां समिपत्राणि समर्पयामि। समिपत्रान्ते समीपत्र के बाद धतूरा चढ़ा दीजिए भोले बाबा को। ओम उदुत्यञ्जात भेद सन्देव वहन्ति केतवादृशे विश्वाय सूर्यं मा। ओम भूर्भुवः स्वः धतूरा समर्पयामि। धतूरा के बाद विजया हो तो विजया भोले बाबा को चढ़ा दीजिए। ओम बीजं धनुकपर्दिनो विशल्यो बाणवा उता अने नस्याजा इघवा आभुरस निसंगतिः। ओम भूर्भुवः स्वः विजयापानं समर्पयामि। सिंदूर। ओम सिंधौर्वप्राग्मने सुघनाशो वात प्रमिया च वाघटसधारा अर्कोटवाजी काष्ठाभिधन्नोर्भिः पिन्नवानः सिंधूरं समर्पयामि। सिंधूरान्ते अभीरं चाकुलालं समर्पयामि। ओम अहिरे वैभोगै प्रियेति बाहुज्यायां हेतिं परिबाधमानः हस्तग्नो विश्वान् वैद्यान् विद्वान् पुमां पुमागुंसं परिपात विश्वतः अभीरं चाकुलालं समर्पयामि। सुगंधित इत्र लग चढ़ाइए। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताता। ओम भूर्भुवः स्वः श्री सूर्यादि नवग्रह देवताभ्यो नमः। श्री रुद्रकलश देवताभ्यो नमः। सुगंधित नाना परिद्रव्याणि समर्पयामि। धूप। ओम धूरस धूर्व धूर्वन्तं धूर्वतं जोष्मान् धूर्वतितं धूर्वयं वयं धूर्वामह देवानाम शिवपितमगुं शशितमं पवृतमं जुष्टतमं देवहूतमं मा धूपं धूपं प्रतिगृहीतां मा धूपोऽहं दीपम्। ॐ चन्द्रमा अपस्वन्ताशुपर्णो धावते दिवि रैष्मं सङ्गमं बहुलं पुरुष्पशागुं हरिरेतिका निक्रदन्दता। ॐ भूर्भुवः स्वः प्रज्वलद्दीपं दर्शयामि। दीपान्ते हस्तो प्रक्षाल्यं नैवेद्य। ॐ अन्नपातेन नो देया नामीवस्य सुष्मिणाः प्रापधातारन्तारिषा ऊर्जा नो देहि द्विवाधे चतुष्पदे। ॐ भूर्भुवः स्वः श्री सूर्यादि नवग्रह देवताभ्यो नमः। रुद्रकलश देवताभ्यो नमः। नैवेद्यं नैवेद्यामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। करोत वर्धन। ओम अग्गुं सुनाते अग्गुं सो प्रचितां परुका परुकन्दस्ते सोमवतु मदाय रसो अच्युता। ओम भूर्भुवः स्वः करोत वर्धनान्ते चन्दनं समर्पयामि। ऋतुफलं समर्पयामि। ओम इमा रुद्राय तपसे कपर्दिनो नेक्षाय द्वीराय प्रभारामहिमती यथा समशतं द्विपदे सं चतुष्पदे विश्वां पुष्टाग्रामे अस्मिन्नातुरं मा। ओम भूर्भुवः स्वः ऋतुफलं समर्पयामि। ऋतुफलान्ते ऐलाङ्ग्लौं मुशुद्धर्थे ताम्बूलं समर्पयामि। ताम्बूलान्ते द्रव्यदक्षिणाम्। ॐ यद्दत्तं यत्परादानं यत्पूजाश्च दक्षिणा तदग्निष्वेष्वकर्मणः स्वदेशेवेषु नो दधता। ॐ भूर्भुवः स्वः द्रव्यदक्षिणां समर्पयामि। कर्पूरनीराजनम्। आरार्तिपार्थिगुं रजः पितुरुप्राहिधामभिः दिवगुं सदा गुं शिविते वितिष्ठते आत्वेषां वर्धते तमः। कर्पूरनीराजनं समर्पयामि। मन्त्रपुष्पाञ्जलिम्। ॐ नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त। गृहाण परमेश्वर तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। मंत्रपुष्पांजलिं समर्पयामि। प्रदक्षिणा। ॐ जे तीर्थानि प्रचलन्ति सखाहता निखङ्गिनः ते काग्गुं सहस्रयोजनेव धन्वान् तन्मसि। प्रदक्षिणायां समर्पयामि। प्रदक्षिणायान्ते हाथ में अक्षत फूल लेकर के बड़े भाव से प्रार्थना करें। श्री सूर्यादि नवग्रह देवताओं से, श्री चतुर्लिंग तो भद्र भगवान, रुद्र कलश भगवान से हम प्रार्थना करेंगे कि जो भी हमने आपका पूजन अर्चन वंदन किया उसमें जो हमसे गलतियां हों हमें क्षमा करें, हमारी पूजा को स्वीकार करें, हमारे घर में परिवार में सुख शांति समृद्धि प्रदान करें। ऐसी मंगल कामना करते हुए हम बड़े भाव से भगवान भोलेनाथ से प्रार्थना करेंगे। गंगाधर महादेवा पार्वती प्राण वल्लभा आगच्छ भगवान ईशा स्तंभेस्मिन् सन्निधो भवा। ओम भूर्भुवः स्वाहा। वृषवाहनाय देवाय पार्वती पतये नमः। वरदार्धकायाय नमश्चंद्राय अर्धमौलिने पंचवक्त्रवसारूढ़ा त्रिलोचन सदाशिवा चंद्रमौली महादेवा मम स्वस्ति करो भवा। सूर्याशौर्यमथेन्दुरुच पदवीं सन्मङ्गलं मंगला सद्बुद्धिं च बुधो गुरोश्च गुरुतां शुक्रं सुखं शंसनेर्राहुर्बाहुबलं करोतु सततं केतुकुलस्योन्नति नित्यं प्रीतिकरा भवन्तु मम ते सर्वेऽनुकूलाग्रह सर्वेऽनुकूलाग्रह। ॐ भूर्भुवः स्वः श्री सूर्यादि नवग्रह देवताभ्यो नमः। श्री चतुर्लिंगतो भद्रमण्डलस्य देवताभ्यो नमः। श्री रुद्र कलश देवताभ्यो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। हाथ में जल ले लें। अनेन पूजनेन कृतेन श्री सूर्यादि नवग्रह देवता श्री चतुर्लिंगतो भद्र देवता श्री रुद्र कलश देवता पूजनेन पर्यन्तान् नमः। संशक्राय नमः, इंद्राय नमः, इंद्र चौराय नमो नमः। हाथ में अक्षत फूल लेकर के भगवती का ध्यान करेंगे। ओम विद्योद्याम समप्रभां नृपतिं स्कन्धस्थितां भीषणां कन्याभिकरवालखेटविलसा हस्ताविरासेवितां हस्ते चक्रगदाशिखेटविशखां चापं गुणं तर्जनी बिभ्राणां मनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। उद्याद्भानुसहस्रकान्तिमरुणा क्षौमं शिलोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जे ददतीं त्रिनेत्रविलसा वक्तारविन्दश्रियं देवी बद्धेमांसुरत्नमुकुटा वन्दे रवीन्द्रस्थिताम्। ॐ भूर्भुवः स्वः भगवती श्री दुर्गा देव्यै नमः। ध्याये ध्यानं ध्यानार्थे यच्छत् पुष्पाणि समर्पयामि। हाथ में पुष्प लेकर के भगवती को आसन दें। ओम हिरण्यवर्णां हरणीं सुवर्णत्रयां चंद्रां हिरण्महीं लक्ष्मीं जातवेदोम आवह। ओम भूर्भुवः स्वः भगवती श्री दुर्गा देव्यै नमः। दिव्य आसनं समर्पयामि। चार चार बार जल से स्नान कराएं। ओम आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महिरणाय चक्षसे। ओम भूर्भुवः स्वः पाद्योपाद्यम अर्घं मुखे सर्वांगे स्नानियं जलं समर्पयामि। पंचाम स्नानम। ओम पंचनद्यः सरस्वतीमपियन्ति स्रोतसः सरस्वती तो पंचधाशो देशे भवसरिता। पंचाम स्नानं समर्पयामि। पंचाम स्नानान्ते शुद्धजले स्नानम। ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्विनः श्वेताः। श्वेताक्षोरुणतिरुद्राय पशुपतये कर्णाजामा अवलित्रारौद्रा नभोरूपाः पार्जन्याः। ॐ भूर्भुवः स्वः भगवती श्री दुर्गा देव्यै नमः। शुद्ध जल स्नानं समर्पयामि। वस्त्रम् ॐ युवा सुवासा परिवीदयाग सौश्रेयान् भवति जायमानः तं धीरासकोन्यन्ति स्वाध्यो मनसा देवयन्तः। वस्त्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। चन्दनम् ॐ त्वां गन्धर्वा अकन त्वामिन्द्र त्वां बृहस्पति त्वामोगधे सोमो राजविद्वान् यच्छ महादमुच्यतः। ॐ भूर्भुवः स्वः भगवती श्री दुर्गा देव्यै नमः। चन्दनं दुलेपनं समर्पयामि। चन्द्रान्ते अच्छत ॐ अच्छन्नमी मदन्तः या प्रिय अधुगता स्तोगता स्वभानवो विप्राणविषयमति जोजविन्द्रते हरि अच्युतानि समर्पयामि। अच्युतान्ते पुष्पमाल्याम् ॐ औषधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सरुज्वरी वीरुधः पारिष्णवः पुष्पमाल्यां समर्पयामि। पुष्पमालान्ते बेलपत्र दो ही वाला चाहिए। ॐ नमो बिल्मने च कवचने च नमो वर्मणे च वरूधने च नमः सुधाय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। बेलपत्राणि समर्पयामि। बेलपत्रान्ते भगवती श्री दुर्गा देव्यै नमः। समीपत्र ॐ अमङ्गलानां च शमनी शमनीं दुष्कृतस्य च दुःस्वप्ननाशिनी धन्यां प्रपद्येयं शमीं शुभां। समीपत्राणि समर्पयामि। समीपत्रान्ते सिन्दूर ॐ सिन्धोरिव प्राग्वनेषु गणाशो वातप्रमिया जिह्वा गीतश्च धारा अर्को न बाजी काष्ठाभिदन्नोर्मिभिः पिन्नमाना सिन्दूरं समर्पयामि। सिन्दूरान्ते कबीरं च गुलालम् ॐ ऐरे वैभोगय पर्येति बाहुज्यायां हेतिं परिबाधमानः हस्तघ्नो विश्वान् वैव्यान् विद्वान् पुमा पुमा गुंसं परिपात विश्वतः। अबीरं च गुलालं समर्पयामि। सुगन्धित इत्र ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमे बन्धनान् मुक्तोर्मुक्षीमामतात्। सुगन्धित इत्रं समर्पयामि। धूप धूप है जले उसमें रख दो कटोरा में। तो आइए इधर से। इसमें पंडित जी इसमें धूरस धूर्वधूर्वन्तं धूर्वतितं जोष्मान् धूर्वतितं धूर्वयं वयं धूर्वामः देवानामसि बभितमगुं शशितमं पपितमं जुष्टतमं देवहूतमं मा धूपं समर्पयामि। धूपान्ते प्रज्वलद्दीप ॐ चन्द्रमा मनसो जातचोः सूर्यो वजायत श्रोत्राद्वायो च प्राणच मुखदग्निरजायत। ॐ भूर्भुवः प्रज्वलद्दीपं दर्शयामि। दीपान्ते हस्तो प्रक्षाल्यम्। हाँ धूप उधर इसमें से पंडित जी। हो गया जी। नैवेद्य पद्भ्यां भो मृदिशा श्रोत्रा तथा लोकान् कल्पयन्न नैवेद्यं नैवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। आचमन कराएंगे। आचमनीयं जलं समर्पयामि। आचमन के बाद ग्रास मुद्र का ओम प्राणाय स्वाहा, उदानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, अपानाय स्वाहा। मध्ये मध्ये उत्तरापूषणम् आचमनीयं जलं समर्पयामि। करोतु वर्धन। ओम अग्गुं सुनाते अग्गुं सो प्रचितां परुगा परुगन्धस्ते सोमवतु मदाय रसो अच्युता। ओम भूर्भुवः स्वः करोतु वर्धनान्ते चन्दनं समर्पयामि। ऋतुफलम ओम जाः फलनिर्जा अफला अपुष्पा जाश्च पुष्पाणि बृहस्पति प्रसूस्तान् तानो मुञ्चन्त्वगुं हसः ऋतुफलं समर्पयामि। ऋतुफलान्ते ताम्बूल ओम जत्पुरुषेण हविगदेव जगमतन्वताभ्यसन्तोषासीदा जाङ्घ्रीकुसुमशरद्धभिः ताम्बूलं समर्पयामि। ताम्बूलान्ते द्रव्यदक्षिणा ओम हिरण्यगर्भः समवर्तताग्रे भो दश जातापतिरेकयासि सदाधार पृथिवीदामुदे मां कस्मै देवाय हविगविधेयं मा कृताय पूजाय सद्गुण्यार्थे द्रव्यदक्षिणां समर्पयामि। द्रव्यदक्षिणान्ते कर्पूरार्तिकी ओम आरार्ति पार्थिगुं रजः पितरो प्राहिधामभिः दिवः सदा गुंसि विहितिवितिष्ठात् आं त्वेषा वर्तते तमः आरार्तिक्यं समर्पयामि। मंत्रपुष्पांजलि ओम ओम भूर्भुवः स्वः भगवती श्री दुर्गा देव्यै नमो नमः। ओम नाना सुगंध पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त गृहाण परमेश्वरा। ओम भूर्भुवः स्वः मंत्र पुष्पाञ्जलिं समर्पयामि। प्रदक्षिणा ओम जे तीर्थानि प्रचरन्ति सखाहर्तानि कङ्गिणात् एकागुंसहत योजनेव धन्वा तन्मसि प्रदक्षिणायां समर्पयामि। हाथ में अक्षत फूल लेकर के भगवती से प्रार्थना करेंगे कि जो भी हमने आपका पूजन अर्चन वंदन किया उसमें जो हमसे गलतियां हो हमें क्षमा करें, हमारी पूजा को स्वीकार करें, हमारे घर में परिवार में सुख शांति समृद्धि प्रदान करें, हमारे बच्चों का भविष्य उज्जवल कर उन्हें सद्बुद्धि दें, हमारे पितरों का तरन तारण कर उन्हें सद्गति प्रदान करें। ऐसी मंगल कामना करते हुए हम बड़े भाव से भगवान से, भगवती दुर्गा देवी से, महाकाली महालक्ष्मी महासरस्वती माताओं से हम प्रार्थना करेंगे। ओम उत्तप्ते में रुचिराम रविचंद्र वहिना नेत्रां धनुशरयुता कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ओं भूर्भुवः स्वः श्री शाम्ब सदा श्री भगवती दुर्गादेव्यै नमः, महाकाल्यै नमः, महालक्ष्मी नमः, महासरस्वत्यै नमः। प्रार्थनापूर्वकम् अनंत कोटि नमस्कारान् समर्पयामि। ओम भूर्भुवः स्वः श्री, हाथ में जल ले लें, बोलिए अनेना पूजनेना कृतेना श्री भगवती महाकाली महालक्ष्मी महासरस्वती पूजनेना प्रियंतान नमः। शंचक्राय नमः, इंद्राय नमः, इंद्रचौराय नमः। ये हमारे तीनों देव बैठे हैं, जो बीच में है वो ब्रह्मा जी, जो उधर हैं वो विष्णु, और जो इधर है भोलेनाथ बैठे हैं। ये तीनों देव हैं हमारे। ये जो है बहुत ही महान और इनकी जितनी प्रशंसा करें उतनी कम है। बोली दुर्गा मैया की।